नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय सुधाय नित्याय परमात्मने सर्वैकरूपरूपाय विष्णवे सर्वहिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पाय उवाच कर्मानशेषेण पावनानि च सर्वशः उवाच इमेकं दैवतं लोके किं वा वेदं परायणं सुवर्णक्रं प्रपञ्चन्तं प्राप्नुयात् मानवा शुभं को धर्म सर्वधर्माणां भवतः परमो मतः किं च कन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीविष्णुवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवन्नाम सहस्रेण पुरुषः सततोऽधिकः त्वमेव चाक्षयं नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुवर्णमस्यं च यजमानस्त्वमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवर्णेच्छं सर्वदुर्गादिगोपवे ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यत्र पुण्डरीकाक्षं सवयच्चेन्नरः सदा परमं यो महत्तेजः परमं यो महात्मनः परमं यो महद्ब्रह्म परमं योगपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययकृता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे श्रुतपापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि पूजये। ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दो दुष्टप्तदा देवो भगवान् देवकीसुतः अमृतांशोद्भवो वेदं शक्तिर्देवकी नर्तनः त्रिसामाहृदयं तस्य साङ्गद्देवी नियुज्यते विष्णुं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुप्छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुर्निधीयम् देवकी नन्दनः षष्ठेति शक्तिः उद्भवः श्रोवणो देव इति परमो मन्त्रः शङ्खवृन्नन्दकी चक्रीति कीलकम् शार्ङ्गधर्मा गदाधर इत्यस्त्रम् रदाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋजुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु ऐक्यते सहस्रनामसंकीर्तनम् Bye.
त्रं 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 निर्वेदं त्रिभुवनपुरुषं विष्णुमीशं नमामि सर्वाकारमुदगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सकलसहस्रभक्तानाम् आदिभूयाय भूतुते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं विष्णवे प्रभविष्णवे कुण्डलं सफेदवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य एव सिंहासनोपरि आसीनमम्बुधश्यामम् आयताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये विश्वं विष्णुर्वषट्कारो भूतभव्यभद्रः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो हरेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः ज्ञानसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वस्वानुभूतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराजो महास्वनः अनादिनिधनो दाता विधाता लादुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्यत्र सविष्टस्तयो ध्रुवः भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी नन्दी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मः सुरेशः शरणं शर्म विश्वरेखा प्रजाभवः आसंवत्सरो व्याळ प्रत्ययः सर्वदर्शनः अतः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरक्षितः वृषाकपिनमेयात्मा सर्वयोगविनिस्तृतः वसुर्वसुमनः सत्यः समात्मा समितसमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा वक्रो विश्वयोनिषु तिस्रवाः अमृतः शाश्वतस्थाणो वरारोहो महातपः सर्वगः सर्वविद्वानो विश्वसेनो जनार्दनः वेदो वेदविदं यज्ञो वेदाङ्गो वेदविद्वैः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्टः चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिपः अनघो विजयो देता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः सुचिरुचिरः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महासाहो महाबलः महाबुद्धिः महावीर्यो महासिद्धिर्महाद्युतिः अनिर्देश्य बहुश्रीमान् अमेयात्मा महाद्युतिः महेश्वासो महीकर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदापतिः हरिचित्तमनोहंसः सुवर्णो गुजगोत्तमः हिरण्यनाभः सुतवाः पद्मनाभः प्रजापतिः अमृतसर्वसिंहः सन्दाता सन्निनाशिरः अजो दुर्दर्शनः सहस्राद्विसुतात्मा सुरारिणः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषः सर्वे वाचस्पतिरुदाहरी अग्रणी ब्राह्मणी
सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत संवृतनः अवसंवत्सरो वर्णी अनितो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदुर्गिस्वभुक्तिः सत्कर्ता सत्कृतः साधु जगन्नारायणो नरः असंज्ञेयो प्रमेयात्मा विशिष्टाशिष्टबुद्धिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धिसाधनः वृषाली वृषभो विष्णु वृषभर्वा विष्णोदरः वर्धनो वर्धमानश्च विविधस्तुतिसागरः सुभृतो दुत्तरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूप श्रीविश्वप्रकाशनः ओजस्तेजो द्विविधः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्र चन्द्रं दुर्वाक्यकृतिः अमृतान्तोद्भवो भानु शशिबिन्दुसुरेश्वरः औषधञ्जलदस्येतु सज्जधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत्युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजननगरी इष्टो विशिष्टदिष्टेश शिखण्डीनंशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्मणिधरः अच्युतः प्रदितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरः अनुकूलस्य तावत्ता पद्मे पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भश्रीरघु महज्जिगुरुतो वृद्धात्मा महाशोकरध्वजः अतुलस्य नभो भीमा समयज्ञो अमितकविः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितित्रयः वृक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीरनो महाभागो पूर्ववक्षो मनो देव श्रीगर्भाकर्णेश्वरः करणं कारणं कर्ता विकर्ता कानो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो गृहः परग्ने परमस्पष्टं दुष्टं दुष्टसुवेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवकृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शनकालः परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं वेदमव्ययम् अर्थो नद्धो महाकोशो महाभोगो महाधनः अनिर्वण्णः सर्विष्ठो भूधर्मयुगो महामतः नक्षत्रणे विनक्षत्रे क्षमाक्षामसमीनः यज्ञयुज्यो महेन्द्रश्च क्रतुसत्त्वसदाङ्गतिः सर्वदर्शी निपुणात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुगतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वसो व्यापी नैकात्मा वत्सलो वत्सलो वत्सी अनन्तरमोदनेश्वरः धर्मदूतधर्मदूतरति सहस्रक्षरमक्षरम् अभिज्ञाता सहस्रांशो विधाता कृतलक्षणः अगस्त्यनेमि संस्कस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवमृत्युः उत्तरोगो प्रतिगोप्ता ज्ञानगम्यपुरातनः शरीरभूतवृद्धोक्ता कपीन्द्रो भूरिलक्षणः सोमको मृतः सोमा पुरुषत्तमः विनयोगे सत्यो दासात्मतिः जीवो विनयता साक्षी मुकुन्दो मितविग्रहः अम्बो निधिरनन्दात्मा महोदधिशयोक्तः अजो महर्षयो विद्यामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनी वलिः त्रिपदस्त्रीकरः दक्ष महासिन्धः महावराहो गोविन्द सुषेण कनकाम्बरी
पुण्यो गमीनो गमनो मुक्तचक्रकलाधरः वेदस्वाङ्गो जगत्कृष्णो दुरसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनः भगवानन्दी वनमालीललायतः आदित्यो ज्योतिरादित्य सविष्णुदशरथः सुरन्वरणप्रभरसुधारुणो धरणिधरः देवसुसर्वदुर्व्यासो वानस्पतयो नः किसामा सामा निर्वाणं केशजं विशं सन्न्यासकृष्णमस्नान्तो निष्ठा शान्तिपरायणः सुवाङ्गशान्तिदस्रष्टा कुमुदं कुलेशयः गोवितो गोपरिगोतां शवातो शक्यः नैवत्ते निवृत्तात्मा संक्षेप्ता क्षेमदुःशिवः श्रीवत्सवशा श्रीवासः श्रीमति श्रीमहामनः श्रीमान् लोकत्रयश्रेयः स्वच्छस्वच्छसदानन्दो वन्देतो विनयशः विधिरात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वदर्शनशो मणिशस्त्रशस्त्रशः भूषयो भूषणो अनिरुद्धो कटिरथा प्रद्युम्नो निरविक्रमः बालनेमिनिवाहीर शौरी सूरतेश्वरः त्रिलोकात्मा त्रिलोकेश केशवाकेशः कामदेवः कामपालः कामी कान्तपुत्रः अनिर्देशो भूषिष्णो नीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजः महावरः महाक्रतुर्महायज्वा महायज्ञो महाहविः सर्वस्वप्रियस्तोत्रं सूर्यस्तोत्रारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेखा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनामभिः सद्गति सद्गति सद्धा सद्बुद्धि सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुरेयो नरः दर्पः तत्पदो दुग्धो दुर्धर्मोराकरः विश्वमूर्ते महामूर्ते तीर्थमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः लोकबन्धो लोकनाथो मानवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गरी वीरः विषमः शून्यो गुणासीरजलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदुः सुमेधा मेधदो धन्यः सत्यमेधाधराधरः तेजो वृषो दुहितरः सर्वशस्त्रमृगाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाधरः चतुर्मूर्ति चतुर्बाहुश्चतुर्व्यूहश्चतुर्दधिः चतुरात्मा चतुर्भावः चतुर्वेदविदेवः समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिणः सुभान्तो लोकसारण्यः सुतन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अल्पोपादसनिसृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाभतो महाभक्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृतांशो मृतवतु सहस्राक्षी सप्तदीपा
दुर्गतमो गीतमय पुण्यश्रवण कीर्तन उत्तारणो दुष्कृत्या पुण्यो दुःसौम्यनाशनः वीरः रक्षणः सन्तो जीवनं पर्यवसितः अनन्तरूपो अनन्तश्रीकृतमनुजयः चतुरस्रो कबीरात्मा विजितो व्याजितो निशः अनादिभूतो लक्ष्मी सुधीरो विराजः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासः प्रजाकरः ऊर्ध्वगः सत्पदाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयं प्राणदृक् प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजराधिकः ऊर्ध्वस्वस्थस्थानः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञः यज्ञाङ्गो यज्ञवाहनः यज्ञकृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञकुह्यमन्नाद एव च आत्मयोनि स्वयं जातो वैतानः सामगायिनः देवकी नन्दनस्रष्टा चिकीर्षपावनासनः शङ्खबृन्नद्दकी चक्री शार्ङ्गदल्पादराजनः तदाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुधो वनमालीधरीशाङ्गी चक्री चक्री चरन्दकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु वनमालीधरीशाङ्गी चक्री चक्री चरन्दकी श्रीमन्नारायणो विष्णु वासुदेवो विरक्षतु वनमालीधरीशाङ्गी केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं यैनं शृणुयात् नित्यं यस्यापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोऽमृतेन च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योदरसमृद्धस्य शूद्रसुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्हार्थी च धर्माप्नुयात् कामानवाप्नुयात् कामी प्रजाति चाप्नुयात् प्रजां भक्तिमान्यः सदोत्ताय शुचिसद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो धृतिमान् वररूपगुणान्वितः रोगात्तो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्नापदः दुर्गान्यतिरत्रासु पुरुषं पुरुषोत्तमं सुरन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं समधीयानां श्रद्धा भक्तिसमन्विता विचेतात्मा सुरक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न समात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दोषचन्द्रार्कनक्षत्रं तं दिशो भूर्महोदधिः वासुदेवस्य गीतेन विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेजं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकाम्याहुं क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रदर्शनः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तदा साङ्ख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं बृहद्भूताननेकशः त्रिलोकान् व्याप्य भूतात्मा बुद्धे विश्वभुवव्ययः इमं सर्वं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्यैषे पुरुषः श्रेयं प्राप्तुं सुखानि च विश्वेश्वरमदं देवं जगतं प्रभुमव्ययम्
गजन्ते पुष्कराक्षं न ते यान्ति पराभवम् ॐ नमः इति। अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानाम् अनुरक्तानां भ्राता भव जनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नमः इति। व्यास उवाच वासनात् वासुदेवस्य वासितं देवहृदयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते ॐ नमः इति। पार्वती उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन ॐ नमः इति। ब्रह्मोवाच नमो सनताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्रीसहस्रकोटियुगधारिणे ॐ नमः इति। सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूते ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णा शिथिलाक्षपिता घोरेश्वराणि स्वतमानाः सङ्कीर्तनारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। మన ఛానల్లో ప్రసారమవుతున్న అన్ని భక్తి కార్యక్రమాలు మరియు ఇతర కార్యక్రమాల లింకు మీ మొబైల్కి రావాలి అనుకుంటే డిస్క్రిప్షన్లో ఉన్న మా వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వండి. అన్ని భక్తి కార్యక్రమాలు మిస్ కాకుండా వీక్షించండి. ఆ భగవంతుని కృపకు కరుణకు పాత్రులవ్వండి. మా కార్యక్రమాలను వాట్సాప్ గ్రూప్లోను టెలిగ్రామ్ గ్రూప్లోను మరియు ఫేస్బుక్ పేజ్లోను కూడా వీక్షించవచ్చు.